ॐ गङ्गादेव्यै नमः। गङ्गालहरी समृद्धं सौभाग्यं सकलवसुधायाः किमपि तन्महैश्वर्यं लीला जनित जगतः खण्डपरशोः श्रुतीनां सर्वस्वं सुकृतमथमूर्तं सुमनसाम् सुधा सौन्दर्यं ते सलिलमशिवन्नः शमयतु दरिद्राणां दैन्यं दुरितमथ दुर्वासनहिदाम् ऋतं दूरीकुर्वन् सकृदपि गतो दृष्टिसरणिः अभिद्रागाविद्याद्रुमदलनदीक्षा गुरुरिह प्रवाहस्ते वारां श्रियमयमपारां दिशतु नः। उदञ्चन्मात्सर्यस्फुटकपटहेरम्बजननी कटाक्षव्याक्षेप क्षणजनित संक्षोभनिवहा भवन्तु त्वं गन्तो हरशिरसि गङ्गाः पुनरमि तरङ्गा प्रोत्तुङ्गा दुरितभरभङ्गाय भजताम् स्मृतिं याता पुंसामकृतसुकृतानामपि च या हरन्त्यन्तस्तन्द्रां तिमिरमिव चन्द्रां सुशरणिः इयं सा ते मूर्तिः सकलसुरसंसेव्य सलिला ममान्तः सन्तापं त्रिविधमथ तापं च हरताम् तवालम्बादम्बास्फुरदलघुगर्भेण सहसा मया सर्वे वाग्या सरणिमथनीताः सुरगणा इदानीमौदास्यं यदि भजसि भागीरथि तदा निराधारो हारोदिमि कथय केशामिह पुरः अपि राज्यं राज्यं तृणमिव परित्यज्य सहसा विलोलद्वानीरं तव जननि तीरं श्रितवताम् सुधातः स्वादीयः सलिलमिदमातृप्ति पिबताम् जनानामानन्दः परिहसति निर्वाणपदवीम् प्रभाते स्नान्तीनां नृपतिरमणीनां कुचतटीम् गतो यावन्मातर्मिलति तव तोयैर्मृगमदः मृगास्तावद्वै मान्निकशतसहस्रैः परिवृता विशन्ति स्वच्छन्दम् विमलवपुषो नन्दनवनम् स्मृतम् सद्यः स्वान्तम् विरचयति शान्तम् सकृदपि प्रगीतम् यत्पापम् झटिति भवतापम् च हरति इदम् तद्गङ्गेति श्रवणरमणीयम् खलु पदम् मम प्राणप्रान्ते वदनकमलान्तर्विलसतु यदन्तः खेलन्तो बहुलतरसन्तोषभरिता न काकानाकाधीश्वरनगर साकाङ्क्षमनसः निवासाल्लोकानां जनिमरणशोकापहरणम्। तदेतत्ते तीरं श्रमशमनधीरं भवतु नः। न यत् साक्षाद्वेदैरपि गलितभेदैरवसितम् न यस्मिन् जीवानां प्रसरति मनोवागवसरः। निराकारं नित्यं निजमहिम निर्वासिततमो विशुद्धं यत्तत्त्वं सुरतटिनि तत्त्वं न विषयः। महादानैर्ध्यानैर्बहुविधवितानैरपि चयन् न लभ्यं घोराभिः सुविमलतपोराशिभिरपि अचिन्त्यं तद्विष्णो पदमखिल साधारणतया तदानाकेनासि त्वमिह तुलनीया कथयनः। नृणामीक्षामात्रादपि परिहरन्त्या भवभयम् शिवायास्ते मूर्ते क इह बहुमानं निगदतु। अमर्षं म्लानायः परममनुरोधं गिरिभुवो विहाय श्रीकण्ठः शिरसि नियतं धारयति याम्। विनिन्द्यान्युन्मत्तैरपि च परिहार्याणि पतितैरवाच्यानि व्रात्यैः सपुलकमपास्यानि पिशुनैः हरन्ति लोकानामनवरममेनांसि कियताम्। कदाप्यश्रान्ता त्वं जगति पुनरेका विजयसे स्खलन्ती स्वर्लोकादवनितलशोकापहितये। जटाजूटग्रन्थौ यदसि विनिबद्धा पुरभिदा अये निर्लोभानामपि मनसि लोभं जनयताम्। गुणानामेवायं तव जननि दोषः परिणतः। जडानन्धान् पङ्गून् प्रकृतिबधिरानुक्तिविकलान् ग्रहग्रस्तानस्ताखिलदुरितनिस्तारशरणीन् निलिम्पैर्निर्मुक्तानपि च निरयान्तर्निपततो नरानं वत्रातुं त्वमिह परमं भेषजमसि। स्वभावस्वच्छानां सहजशिशिराणामयमपारस्ते मातर्जयति महिमा कोऽपि जगति। मुदायं गायन्ति द्युतलमनवद्यद्युतिभृतः समासाद्याद्यापि स्फुटपुलकसान्द्रासगरजा। कृतक्षुद्राघौघानथ झटिति सन्तप्तमनसः समुद्धर्तुम् सन्ति त्रिभुवनतले तीर्थनिवहा। अपि प्रायश्चित्तप्रसरणपथातीतचरितान् नरानूरीकर्तुम् त्वमिव जननि त्वम् विजयसे। निधानं धर्माणाम् किमपि च विधानं नवमुदाम् प्रधानं तीर्थानाममलपरिधानं त्रिजगतः समाधानं बुद्धेरथ खलु तिरोधानमधियाम्। श्रियामाधानं नः परिहरतु तापं तव वपुः पुरोधावं धावं द्रविणमदिराघूर्णितदृशाम् महीपानां नानातरुणतरखेदस्य नियतम्। ममैवायं मन्तुः स्वहितशतहन्तुर्जडधियो। वियोगस्ते मातर्यदिह करुणातः क्षणमपि मरुल्लीलालोलल्लहरिलुलिताम्भोजपटल स्खलत्पांशुभ्रातच्छुरणविसरत् कौङ्कुमरुचि सुरस्त्री वक्षोजच्छरदगरुजम् बालजटिलम् जलन्ते जङ्घालम् मम जननजालम् जरयतु समुत्पत्तिः पद्मारमण पद पद्मामलनखाम् निवासः कन्दर्प प्रतिभट जटाजूट भवने अथायम् व्यासङ्गो हतपतित निस्तारण विधौ न कस्मादुत्कर्षस्तव जननि जागर्ति जगति नगेभ्यो यान्तीनाम् कथय तटिनीनाम् गतमया पुराणाम् संहर्तुः सुरधुनिकपर्दोऽधिरुरुहे कया वा श्रीभर्तुः पदकमलमक्षालिसलिलै तुलालेशो यस्याम् तव जननि दीयेत कविभिः विधत्ताम् निःशङ्कम् निरवधि समाधिम् विधिरहो सुखम् शेषेताम् हरिरविरतम् विद्यतु हरः कृतैः प्रायश्चित्तैरलमथ तपोदानयजनैः सवित्री कामानाम् यदि जगति जागर्ति भवति अनाथ स्नेहार्द्राम् विगलित गतिः पुण्यगतिदाम् पतन् विश्वोद्धर्त्री गद विगलित सिद्धभिषजम् सुधा सिन्धुम् तृष्णाकुलित हृदयो मातरमयम् शिशुः सम्प्राप्तस्तु वामहमिह विदध्या समुचितम् विलीनो वै वैवस्वतनगरकोला हरभरो गता दूता दूरम् क्वचिदपि परेतान् मृगयितुम् विमानानाम् व्रातो विदलयति वीथिर्दिविशदाम् तथा ते कल्याणी यदवधिमहि मण्डलमगात् स्फुरत्कामक्रोध प्रबलतर सञ्जात जटिल ज्वलज्ज्वाला जालज्वलित वपुषाम् नः प्रतिदिनम् हरन्ताम् सन्तापम् कमपि मरुदुल्लासिलहरि छटा चञ्चत् पाथः कणसरणयो दिव्यसरितः इदम् हि ब्रह्माण्डम् सकलभुवनाभोगभवनम् तरङ्गैर्यस्यान्तर्लुठति परितस्तिन्दुकमिव स एव श्रीकण्ठप्रविततजटाजूटजटिलो जलानाम् सङ्घातस्तव जननि तापम् हरतु नः त्रपन्ते तीर्थानि त्वरितमिह यस्योद्धृतिविधौ करम् कर्णे कुर्वन्त्यपि किल कपालिप्रभृतयः इमम् तम् मामम्ब त्वमियमनुकम्पार्द्रहृदये पुनाना सर्वेषामघमथन दर्पम् दलयसि स्वपाकानाम् व्रातैरमित विचिकित्सा विचलितैर्विमुक्तानामेकम् किल सदनमेनः परिषदाम् अहो मामुद्धर्तुम् जननि घटयन्त्या परिकरम् तव श्लाघाम् कर्तुम् कथमिव समर्थो नरपशुः न कोऽप्येतावन्तम् खलु समयमारभ्य मिलितो यदुद्धारादाराद्भवति जगतो विस्मयभरः इति मामीहान्ते मनसि चिरकालम् स्थितवती मयम् सम्प्राप्तोऽहम् सफलयितुमम्ब प्रणयनः स्ववृत्तिव्यासङ्गो नियतमथ मिथ्या प्रलपनम्। कुतर्केष्वभ्यासः सततपरपैशून्यमननम् अभिश्रावम् श्रावम् मम तु पुनरेवम् गुणगणा निते त्वत् को नाम क्षणमपि निरीक्षेत वदनम् विशालाभ्यामाभ्याम् किमिह नयनाभ्याम् खलु फलम् नयाभ्यामालीढा परमरमणीया तव तनुः अयम् हीन्यक्कारो जननि मनुजस्य श्रवणयोर्ययोर्नान्तर्यातस्तव लहरिलीलाकलकलः विमानैः स्वच्छन्दम् सुरपुरमयन्ते सुकृतिनः पतन्ति द्राक्पापा जननि नरकान्तः परवशा विभागोऽयम् तस्मिन्न शुभमयमूर्तौ जनपदे न यत्र त्वम् लीलादलितमनुजा शेषकलुषा अभिघ्नन्तो विप्रानविरतमुशन्तो गुरुसती पिबन्तो मैरेयम् पुनरपहरन्तश्च कनकम् विहाय त्वय्यन्ते तनुमतनुदानाध्वरजुषा मुपर्यम् वक्रीडन्त्यखिलसुरसम्भावितपदः अलभ्यम् सौरभ्यम् हरति सततम् यः सुमनसाम् क्षणादेव प्राणानपि विरहसस्रक्षतभृताम् त्वदीयानाम् लीला चलितलहरीणाम् व्यतिकरात् पुनीते सोऽपि द्रागः पवमानस्त्रिभुवनम् यन्तः सन्त्येके नियतमिह लोकार्थघटकः परे पूतात्मानः कति च परलोकप्रणयिनः सुखम् शेते मातस्तव खलु कृपातः पुनरयम् जगन्नाथः शश्वत्त्वयि विहितलोकद्वयभरः भवत्या हि भ्रात्या धमपतितपाखण्डपरिषत् परित्राणस्नेहश्लथयितुमशक्यः खलु यथा ममाप्येवम् प्रेमा दुरितनिवहेष्वम्ब जगति स्वभावोऽयम् सर्वैरपि खलु यतो दुष्परिहरः प्रदोषान्तर्नित्यत्पुरमथन लीलोद्धृतजटा तटाभोगप्रेङ्खल्लहरिभुज सन्तान विधुतिः बिलक्रोडक्रीडज्जलडमरुटङ्कार सुभग तिरोधत्ताम् तापम् त्रिदशतटिनी ताण्डव विधिः सदैव त्वय्येवार्पितकुशलचिन्ताभरमिमम् यदि त्वम् मामम्ब त्यजसि समयेऽस्मिन् सुविषमे तदा विश्वासोऽयम् त्रिभुवनतलादस्तमयते निराधारा चेयम् भवति खलु निर्व्याज करुणा कपर्दादुल्लस्य प्रणयमिलदर्धाङ्गयुवते पुरारे प्रेङ्ख्यन्तो मृदुलतर सीमन्तसरणौ भवान्या सा पत्न्यस्फुरितनयनम् कोमलरुचा करेणोच्छित्तास्ते जननि विजयन्ताम् लहरयः प्रपद्यन्ते लोका कति न भवतीमत्र भवति मुपाधिस्तत्रायम् स्फुरति यदभीष्टम् वितरसि शपे तुभ्यम् मातर्मम तु पुनरात्मा सुरधुनि स्वभावादेव त्वय्यमितमनुरागम् विधितवान् ललाटे या लोकैरिह खलु सलीलम् तिलकिता तमोहन्तुम् धत्ते तरुणतरमार्तण्डतुलनाम् विलुम्पन्ती सद्यो विधिलिखित दुर्वर्णशरणिम् त्वदीया सा मृत्स्ना मम हरतु कृत्स्नामपि शुचम् नरान्मूढास्तत्। तत्तज्जनपदसमासक्तमनसो हसन्तः सोल्लासं विकचकुसुमभ्रातमिषतः पुनानः सौरभ्यै सततमलिनो नित्यमलिनान् सखायो नः सन्तु त्रिदशतटिनी तीरतरवः यजन्त्येके देवान् कठिनतरसेवास्तदपरे वितानव्यासक्ता यमनियमरक्ता कतिपये अहन्तु त्वन्नाम स्मरणभृतकामस्त्रिपथगे जगज्जालं जाने जननि तृणजालेन सदृशम् अविश्रान्तम् जन्मावधि सुकृतकर्मार्जनकृताम् सताम् श्रेयः कर्तुम् कठिनकृतिनः सन्ति विबुधाः निरस्तालम्बानामकृतसुकृतानाम् तु भवति विना मुष्मिल्लोके न परमवलोके हितकरम् पयः पीत्वा मातस्तव सपदि यातः सहचरैर्विमूढैः संरन्तुम् क्वचिदपि न विश्रान्तिमगमम् इदानीमुत्सङ्गे मृदुपवन सञ्चार शिशिरे चिरादुन्निद्रम् माम् सदय हृदये स्वापय चिरम् बधानद्रागेव द्रढिमरमणीयम् परिकरम् किरीटे बालेन्दुम् नियमय पुनः पन्नगगणै न कुर्यास्त्वम् हेलामितरजनसाधारणधिया जगन्नाथस्यायम् सुरधुनि समुद्धार समयः शरच्चन्द्रश्वेताम् शशिसकलश्वेतालमुकुटाम् करैकुम्भाम्भोजे वरभय निरासौ विदधतीम् सुधाधाराकाराभरणवसनाम् शुभ्रमकर स्थिताम् त्वाम् ये ध्यायन्त्युदयति न तेषाम् परिभवः। दरस्मित समुल्लसद्वदन कान्तिपूरामृतैर्भवज्ज्वलन भर्जितान निशनूर्जयन्ती नरान् चिदेकमय चन्द्रिका चय चमत्कृती तन्वती तनोतु मम शन्तनोः सपदि सन्तनो रङ्गना मन्त्रैर्मीलितमौषधैर्मुकुलितम् त्रस्तम् सुराणाम् गणैः श्रस्तम् सान्द्रसुधा रसैर्विदलितम् गारुत्मतैर्ग्रावभिः वीचेच्छालितकालियाहितपदे स्वर्लोककल्लोलिनी त्वन्तापम् तिरयाधुना मम भव व्याला बलीहात्मनः द्यूते नागेन्द्रकृत्तिप्रमथ गणफणिश्रेणि नन्दीन्दुमुख्यम् सर्वस्वम् हारयित्वा स्वमथ पुरभिदिद्रापणीकर्तु कामे साकूतम् हैमवत्या मृदुलहसितया वीक्षितायास्तवाम्ब साकूतम् हैमवत्या मृदुल हसितया वीक्षितायास्तवाम्ब व्यालो लोल्लासि बलगल लहरि नट घटी ताण्डवम् नः पुनातु विभूषितानङ्गरिपोत्तमाङ्गा सद्यः कृतानेकजनार्तिभङ्गा मनोहरोत्तुङ्ग चलत्तरङ्गा गङ्गा ममाङ्गान्यमलीकरोतु इमाम् पीयूषलहरीम् जगन्नाथेन निर्मिताम् यः पठेत् तस्य सर्वत्र।